चैव विघ्नस्तस्न जायते। शुक्लां वरदरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अभिपिशात सिद्धर्थं पूजिताया सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते स्मरामि। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ गणेशाम्बिकाभ्यां नमो नमः। लक्ष्मीनारायणाभ्यां नमो नमः। उमामहेश्वराभ्यां नमो नमः। वाणीरणगर्भाभ्यां नमो नमः। ॐ शशिपुरन्द्राभ्यां नमः। ॐ मातृपितृचरणकमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय श्रीमङ्गलमहागणाधिपतये नमः। प्रेम से गजानन स्वामी की जय। हरि ओम। ओम विष्णु विष्णु विष्णु। श्रीमद्भगवतो महापुरुषस्य।